सुरासुरा सेवित पाद पंकजा करे विराजत कमनीय पुस्तका विरिंचि पत्नी कमलासन स्थिता सरस्वती नृत्यतु वाचि मे सदा। अथ सुधा कल्लोलिनी। इयं काव्यसुधा ब्रह्मश्रीयुतात् कोम्बंगुळं विष्णुसोमयज्वनः प्रसृता। इयञ्च दुर्गासप्तशतीस्तोत्रस्य कथांशसंक्षेपरूपा। अत्र अस्यां पुष्पिकायाम् अस्माभिः अस्याः काव्यसुधायाः प्रथमो भाग एव केवलं पठ्यते, यस्मिन् सप्तशत्याः प्रथमचरितकथांशः संगृह्य चारु वर्ण्यते। श्रीरमायै नमः। श्रीशारदाम्बा चरणारविन्द प्रक्षालनान्वर्थितनामधेया श्रीतुङ्गभद्रेव सदा सुभद्रा सरस्वती मे सरिसर्तु कामम्। तदीयकल्लोलनिरीयमाणैः जगत्सवित्री करुणांशु दीप्तैः अपेततापत्रयमन्तरिक्षम् कल्याणमस्ताभिहशीकरैर्नः। दुर्गे महाकाळि नमो नमस्ते। मातर्महालक्ष्मी सदा नमस्ते। सरस्वती ज्ञानघनस्वरूपे नमोस्तुते। पालय चण्डिके मां। श्रियं दुहानाम् अमृतं च मातः गृणामि ते कौशिकी भक्तिमेकां। स्वारोचिषे चैत्रकुलावतंसः शयन् मनुत्वे सुरथोऽभिषिक्तः। प्रजाः स्वपुत्राणि वपालयन्तं कोलान्तकाः संयति सार्वभौमम्। तमभ्यभूवन्नथ कालदोषात् देशाधिकारं बतयो बभार। प्रसह्य तत्रापि निजैरमात्यैर्दुरात्मभिः सोऽथहृतेऽधिकारे। तुरङ्गमारुह्य निशीथ एको म्लानाननः काननमाजगाम। सदह्यमानस्य चरोः सुगन्धं ध्वनिं च वेदस्य विभातकाले। श्रान्तोऽपि दूरादनुभूय भूयः विप्राश्रमाभ्यासमवापहृष्टः। मुनिं प्रणम्य अथ स मेधसन्तं सुसत्कृतस्तेन भृशं प्रसन्नः। आरण्यशोभामनुभूय हृद्याम् इतस्ततोऽसौ विचचार तूष्णीम्। आलोच्य राज्यं प्रणयात् प्रजां च कृच्छ्रार्जितां सम्पदम् उत्थिताधिः। किं शिक्षितोऽहं विपदेति चेति छायामिव स्वां सददर्श कञ्चित्। समाधिनामा धनिकोऽस्मि वैश्यः दारैरपत्यैरपि वित्तलोभात् बहिष्कृतः। तेऽपि विपन्नबुद्ध्या विनाशमिष्यन्ति तदस्मि अशान्तः। इत्थं विशन्तं ममतैकहेतोः स्मृत्वा पितृस्नेहलवो न येषां तान् निःश्वसन्तं सुरथः सखायं लब्ध्वा मुनेः सन्निधिमाप भक्त्या। कणं कणं क्षुत्परिपीडितोऽपि विहङ्गमः
चञ्चुषुषाबकानां समर्प्य नीडे भवति प्रसन्नः नरः स्वपुत्रान् प्रति साभिलाषः। सा योगमाया जगदीश्वरस्य विष्णोर्यया संसृति संप्रवाहः मोहाविलेयत्र ममत्वरूपमावर्तमापद्य जना भ्रमन्ति। सर्वेश्वरी संसृति मुक्ति हेतु सनातनी सा वरदा प्रसन्ना नित्या जगन्मूर्तिरनुद्भवापि प्रादुर्भवन्ति सुरकार्यसिद्ध्यै। मुनिः जगन्मोहिनी शारदाम्ब त्वामित्थमाभ्यामुपवर्ण्य भक्त्या श्रद्धां तयोर्वीक्ष्य समाहितात्मा माहात्म्यम् आख्यातुमथ प्रवृत्तः। एकार्णवीकृत्य जगत्प्रशान्ते कल्पान्तकल्लोलशतप्रचारे आनन्दनिद्रोर्मिलसदृगब्जो नारायणः शेषशयो विरेजे। तदा हरेः कर्णमलोद्भवाभ्यां महासुराभ्यां मधुकैटभाभ्याम् अभिद्रुतो हन्तुम् अभीषिधातः नाभीजनाळीकदलाटवीस्थः। प्रसीद सावित्री जगत्सवित्री प्रसीद सन्ध्ये समवेदवन्द्ये। हे विष्णुमाये भगवत्यमेये प्रसीद मे देवि दयापयोधे। प्रवृत्तिशक्तिश्च निवृत्तिशक्तिः निर्वृत्तिशक्तिः सतिवृत्तिशक्तिः स्पन्दोऽपि यामाविशति मनुष्यात् तां वैष्णवीं त्वां शरणं प्रपद्ये। त्रायस्व नारायणि योगनिद्रे परात्परे मोहिनि लोकनाथे। त्रायस्व मामापदि संगतायां ऋते भवत्याः शरणं न जाने। इत्थं स्तवे विह्वलितेन मूर्धन्युत्थापिताञ्जल्युदिते विधात्र कारुण्यमारुण्यमितीक्षणान्ते त्वदीयमाविष्कृतमाशु विष्णोः। सर्वाङ्गकेभ्यो विनिवृत्य विष्णोः तां योगनिद्रां करुणां सुदीप्तां त्वां तामसीति प्रथितां पुरस्तात् प्रकाशमानां द्रुहिणो ननाम। उत्थाय विष्णुः विधिरक्षणोत्कः प्रचक्रमे घोरतरासुराभ्यां भुजायुधो योधनम् अम्ब दिव्यवर्षण्यभुवन्निति वै सहस्रम्। त्वन्मोहितौ उत्पलसम्प्रवृत्तौ वरं वृणीह्यस्मत् इति ब्रुवाणौ वध्यौ भवेतं मम तद्वृणेवाम् इत्यच्युतो व्यापदितावकारुषीत्। अप्लाविते वै सलिलेन देशे जहि त्वमावामिति विष्णुरुक्तः चकर्त कृत्वाशु निजोरुदेशे चक्रेण दैत्यौ गळतः सलीलम्। ऐन्दीवरच्छविम् अनल्पकृतार्द्रदृष्टिं स्मेराननां प्रतिपदिन्दुनिवीतकैश्यां हेमाम्बरां मरकताभरणां धुनानामब्जं दधामि अभयदां हृदि भद्रकाळीम्। ऐन्दीवरच्छविमनल्पकृपार्द्रदृष्टिं स्मेराननां प्रतिपदिन्दुनिवीतकैश्यां हेमाम्बरां मरकताभरणां
ధునానామబ్జం దధామి అభయదాం హృది భద్రకాళీ సురాసురా సేవిత పాద పంకజా కరే విరాజత్ కమనీయ పుస్తక విరించి పత్ని కమలాసన స్థిత సరస్వతీ నృత్యతు వాచి మే సదా.